ఓం నమ శివయ్య అష్ట కష్టాలు పడుతున్నవారు ఈ అష్టకాన్ని వింటే చాలు మీ కష్టాలు తీరిపోతాయి ఈ అష్టకం వల్ల శత్రుబాధలు రోగబాధలు బాధలు తొలగిపోతాయి మీరు ఏ కార్యం తలబెట్టినా విజయం వరిస్తుంది ఆర్థిక పరిస్థితి మెరుగుపడుతుంది మరియు ఈ అష్టకాన్ని పఠించడం వల్ల ఆరోగ్యం ఐశ్వర్యం ధనప్రాప్తి కలుగుతుంది భక్తితో శ్రద్ధతో ఈ శివాష్టకాన్ని వినండి ఆ పరమశివుని అనుగ్రహం పొందండి ప్రభుం ప్రాణనాథం విభుం విశ్వనాథం జగన్నాథనాథం సదానందభాజం భవద్భవ్య భూతేశ్వరం భూతనాథం శివం శంకరం శంభుమీశానమీడే ण्डमालं तनो सर्पजालं महाकालकालं गणेशादिपालम् जटाजूटगङ्गोत्तरङ्गेर्विशालं शिवं शङ्करं शम्भुमीशानमीडे मुधा माकरं मण्डय महामण्डलं भस्मभूषादरथम् अनाधिं ह्यपारं महामोहमारं शिवं शङ्करं शम्भुमीशानमीडे वटाधोनिवासं महाटाटहासं महापापनाशं सदा सुप्रकाशम् उमेशं गणेशं गिरीशं महेशं शिवं शङ्करं शिम्भुमेशानमीरे शें गिरीन्द्रात्मजा सङ्गृहीता ददेहम् गिरौ संस्थितम् सर्वदापन्नगेहम् परब्रह्म ब्रमादिभिर्वन्द्यमानम् शिवं शङ्करं शिंभुमीशानमीडे कपालं त्रिशूलं खराभ्यं दधानं पदं भोजनं रायकामं दधानम् भलिवदयानं सुराणं प्रधानं शिवं शङ्करं शिंभुमिशानमीडे शिरश्चन्द्रगात्रम् घणानन्दपात्रम् त्रिनेत्रम् पवित्रम् धनेशस्य मित्रम् अपर्णा कळत्रम् सदासश्चरित्रम् शिवम् शङ्करम् शम्भुमीशानमीदे हरम् सर्पहरम् चिताभो विहरम् भवम् वेदसारम् निर्विकारम् स्मसाने वसन्तम् मनोजम् दहन्तम् शिवम् शङ्करम् शिम्भुमीशानमीरे स्वयम् यः प्रिपाते नरश्मूलपाणि पटे स्तोत्ररत्नम् त्रिह प्राप्य रत्नम् सुपुत्रम् सुधान्यम् सुमित्रं कळेत्रं विचित्रं समासाद्य मोक्षं प्रयाति इति श्री शिवाष्टकम् सम्पूर्णं ना वीडियो कनक कुक्ति न लैक्ति षेर् सब्स्क्रैब्